सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणम् अष्टमस्कन्धः अथ पञ्चमोऽध्यायः। श्रीशुक उवाच राजन् उदितं यत्तत्ते हरेः कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवतं त्वन्तरं शृणु। पञ्चमो रैवतो नाम मनुस्तामससोदरः बलिविन्ध्याधयस्तस्य सुतार्जुनपूर्वकाः विभुरीन्द्रसुरगणा राजन् भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाह्वादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठैर्सुरसत्तमैः तयो स्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं वैकुण्ठकल्पितो येन लोको लोकनमस्कृतः रमया प्रार्थयमानेन देव्या तत्प्रियकाम्यया तस्यानुभावः कथितो गुणाश्च परमोदयाः भौमान् रेणून् विममे यो विष्णोर्वर्णयेद्गुणान्। षष्ठश्च चक्षुषः पुत्रः चाक्षुषो नाम वै मनुः पूर्वपुरुषसुद्युम्न प्रमुखाश्चाक्षुषात्मजाः इन्द्रो मन्त्रद्रुमस्तत्र देवाप्यादयो गणाः मुनयस्तत्र वैराजन् हविष्मद्वीरकादयः तत्रापि देवः सम्पूज्यां वैराजस्याभवत् सुतः अजितो नाम भगवान् अंशेन जगतः पतिः पयोधिं येन निर्मध्य सुराणां साधिता सुधा भ्रममाणोऽम्भसि धृतः कूर्मरूपेण मन्दरः। राजोवाच यथा भगवता ब्रह्मन् मदितः क्षीरसागरः यदर्थं वा यतश्चात्रिं दधाराम्बुचरात्मना यथामृतं सुरैर्प्राप्तं किञ्चान्यदभवत् ततः एतद्भगवतः कर्म वधस्व परमाद्भुतं त्वया सङ्कथ्यमानेन महीम्ना सत्वतां पतेः नातितृप्यति मे चित्तं सुचिरं तापतापितं। सुत उवाच सम्पृष्टो भगवान् एवं द्वैपायनसुतो द्विजाः अभिनन्द्य हरेर्वीर्यम् अभ्याचष्टुं प्रचक्रमे। श्रीशुक उवाच यदा युद्धे असुरैर्देवा बाध्यमानाशितायुधैः गतासवो निपतिता नोत्तिष्ठेरन् स्म भूयशः यदा दुर्वाससः शापात् सेन्द्रालोकास्त्रयो नृप निःश्रीकाश्चाभवंस्तत्र निशुरैर्युज्याधयक्रियाः निशाम्यैतत्सुरगणा महेन्द्रवरुणादयः नाद्य गच्छन् स्वयं मन्त्रैर्मन्त्रयन्तो विनिश्चयम्। ततो ब्रह्मसभां जग्मुः मेरोर्मूर्धनि सर्वशः सर्वं विज्ञापयाञ्चक्रुः प्रणताः परमेष्टिने स विलोक्येन्द्रवायुवाधीन् निस्सत्त्वान् विगतप्रभान् लोकान् अमङ्गलप्रायान् असुरानयता विभुः समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्पुल्लवदनो देवान् स भगवान् परः अहं भवो यूयं मतोऽसुराधयो मनुष्यतिर्यग्ध्रुमघर्मजातयः यस्यावतारांश कला विसर्जिता व्रजाम सर्वे शरणं तमव्ययं न यस्य वध्यो न च रक्षणीयो नोपेक्षणीया धरणीय पक्षः अतापि
विसर्गस्थितिसंयमार्थं दत्ते रजःसत्त्वतमांसि काले अयं च तस्य स्थितिपालनक्षणः सत्वं जुषाणस्य भवाय देहिनां तस्माद् व्रजामः शरणं जगद्गुरुं स्वानां स नो धास्यति शं सुरप्रियः। श्रीशुक उवाच इत्याभाष्य सुरान् वेदाः सह देवैररिन्दम अजितस्य पदं साक्षात् जगाम तमसः परम् तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रूत् दैवीभिः गीर्भिस्त्वावहितेन्द्रियः। ब्रह्मोवाच अविक्रियं सत्यमनन्तमाध्यं गुहाशयं निष्कलमप्रतर्क्यं मनोघ्रयानं वचसा निरुक्तं नमामहे देववरं वरेण्यं विपश्चितं प्राणमनोधियात्मनाम् अर्थेन्द्रियाभासमनिद्रमव्रणं छायात्तपौ यत्र न गृध्रपक्षौ तमक्षरं कं त्रियुगं व्रजामहे अजस्य चक्रं ध्वजयेर्यमानं मनोमयं पञ्चदशारमाशु त्रिणाभिविद्युच्चलमष्टनेमि यदक्षमाहोस्तमृतं प्रपद्ये य एकवर्णं तमसः परं तद् अलोकमव्यक्तमनन्तपारम् आसाञ्चकारोपसुपर्णमीनम् उपासते योगरतेन धीराः न यस्य कश्चातिति तर्ति मायां यया जनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशम् नमाम भूतेषु समं चरन्तम् इमे वयं यत्प्रिययैव तन्वा सत्त्वेन सृष्टा बहिरन्तराभिः गतिं न सूक्ष्मां ऋषयश्च विद्महे कुतो सुराध्या इतरप्रधानाः पादौ महीयं स्वकृतैव यस्य चतुर्विधो यत्र हि भूतसर्गः स वै महापुरुषात्मतन्त्रः प्रसीदतां ब्रह्म महाविभूतिः अम्बस्तु यद्धेत उदारवीर्यं सिद्ध्यन्ति जीवन्त्युतवर्धमानाः लोकास्त्रयोता किल लोकपालाः प्रसीदतां ब्रह्म महाविभूतिः सोमं मनो यस्य समामनन्ति दिवौकसां वै बलमन्दायुः ईशो नघानां प्रजनः प्रजानां प्रसीदतां नः स महाविभूतिः अग्निर्मुखं यस्य तु जातवेदा जातः क्रियाकाण्डनिमित्तजन्मा अन्तः समुद्रेणुपचन् स्वधातून् प्रसीदतां नः स महाविभूतिः यच्चक्षुरासीत् तरणिर्देवयानं त्रयीमयो ब्रह्मण एष धिष्ण्यं द्वारं च मुक्तेरमृतं च मृत्युः प्रसीदतां नः स महाविभूतिः प्राणादभूद्यस्य चराचराणां प्राणः सगो बलमोजश्च वायुः अन्वास्म सम्राजमिवानुगावयं प्रसीदतां नः स महाविभूतिः श्रोत्राद् दिशो यस्य हृदश्च कानि प्रजिज्ञिरेकं पुरुषस्य नाभ्याः प्राणेन्द्रियात्मासु शरीरकेतं प्रसीदतां नः स महाविभूतिः बलान् महेन्द्रस्त्रिदशाः प्रसादात् अन्योर्गिरीशो दिशनात् विरिञ्चः केभ्यश्च छन्दांसि ऋषयो मेढ्रतः कः प्रसीदतां नः स महाविभूतिः श्रीवक्षसः पितरश्चाययासन् धर्मः स्तनादितरः पृष्ठतो भूत् द्यौर्यस्य शीर्ष्णोऽप्सरसो विहारात्
प्रसीदतां नः स महाविभूतिः विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्यासीद्भुजयोर्बलं च ओर्वोर्विडोजोऽङ्घ्रिरवेदशूद्रौ प्रसीदतां नः स महाविभूतिः लोभोदरात् प्रीतिरुपर्यबुद्ध्युतिः नस्तः पशव्यः स्पर्शेन कामः भ्रुवोर्यमः पक्ष्मभवस्तु कालः प्रसीदतां नः स महाविभूतिः द्रव्यं वयः कर्म गुणान् विशेषं यद्योगमाया विहितान् वदन्ति यद्धुर्विभाव्यं प्रबुद्धापबाधं प्रसीदतां नः स महाविभूतिः नमोऽस्तु तस्मा उपशान्तशक्तये स्वाराज्यलाभप्रतिपूरितात्मने गुणेषु मायारचितेषु वृत्तिभिः न सज्जमानाय नभस्वधूतये सत्वं नो दर्शयात्मानम् अस्मत्करणगोचरं प्रपन्नानां दिदृक्षूणां सस्मितं ते मुखाम्बुजं तैस्तैर्स्वेच्छादृतैरूपैः काले काले स्वयं विभो कर्म दुर्विषहं यन्नो भगवांस्तत्करोति क्लेशभूर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्थानां न तथैवार्पितं त्वयि नावमः कर्मकल्पोऽपि विफलायेश्वरार्पितः कल्पते पुरुषस्यैष स ह्यात्मा दयितो हितः यथा हि स्कन्दशाकानां तरोर्मूलावसेचनम् एवमाराधनं विष्णोः सर्वेषामात्मनश्च हि नमस्तुभ्यमनन्ताय दुर्वितर्क्यात्मकर्मणि निर्गुणाय गुणेशाय सत्त्वस्थाय च साम्प्रतम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमदने पञ्चमोऽध्यायः। अथ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः।